नमो नमः। अधुना श्रीमद्भगवद्गीतायाः अष्टादश अध्यायस्य पञ्चमः श्लोकः प्रारभ्यते। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चेते तस्य हेतवः। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चेते तस्य हेतवः। मनुष्यः मनसा वाण्या एवं शरीरेण शास्त्रस्य अनुकूलम् अथवा शास्त्रविरोधी यत् कर्म करोति तेषां कर्मणां पञ्चलक्षणानि भवन्ति, पञ्चकारणानि भवन्ति। अर्थात् प्रत्येकं कार्यस्य पञ्चकारणानि भवन्ति इति पूर्वं यथा उक्तं, पञ्च अधिष्ठानं कर्ता करणं विविधचेष्टाः दैवम् अत्र पञ्चकरणानि एव कथितमस्ति त्रयोदश श्लोके। पुनश्च तस्यैव अनुवर्तनम् अत्रैव भवति। प्रत्येकं कार्यस्य पञ्चकारणानि वर्तन्ते इति परमात्मना श्रीकृष्णेन कथितं। कार्यं शास्त्रयुक्तं भवतु अथवा शास्त्रसम्मतं न भवतु, शास्त्रस्य अनुकूलेन कार्यं कृतमस्तु अथवा शास्त्रविरोधेन कृतमस्तु, विना शास्त्रस्य विचारण करणीयमस्तु, कर्तव्यमस्तु, सर्वेषाङ्गैव पञ्चकारणानि अत्र भवन्ति। पुनश्च षोडशश्लोके कथितमस्ति, तत्रैवं सति कर्तार मात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। तत्रैव सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृतबुद्धित्वात् न स पश्यति दुर्मतिः। दुर्मतिः यस्य बुद्धिः न भवति तत्र एव तेषु कार्येषु एव आत्मानं कर्तार, कर्तारमात्मानं, आत्मानं कर्तारम् इति मन्यते। दुष्ट मनुष्यः दुर्बुद्धिः मन्दमतिः सर्वत्र कार्येषु परमात्मनः विषये न चिन्तयति, अहमेव कर्ता, अहमेव कारणं, मम द्वारा इदं भूतम्, अहम् एतादृश अस्ति इति चिन्तयति। पश्यति अकृतबुद्धित्वात्, अकृतबुद्धित्वात् न च पश्यति दुर्मतिः। बुद्धिहीनत्वात् स परमात्मनः परमेश्वरस्य भावं न विजानाति,
तस्य भावं न अनुभवति सर्वत्र अहंकार समाश्रितत्वात् दुर्मतिः परमात्म ज्ञान विरहिताचरणं करोति यस्य नाहंकृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते यस्य न अहंकृतः भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते यस्य पुरुषस्य अंतकरणे अहंकर्ता अहंकर्ता ईदृशः भावः न भवति तथा यस्य बुद्धिः सांसारिक पदार्थेषु कर्मसु आसक्ता न भवति सपुरुषः हत्वापि वास्तवेन न हतः भवति न पापेषु बद्धः भवति अर्थात् निर्लिप्तत्वात् सः एतेषु बद्धः न भवति अर्थात् अहंकारविरहितः पुरुषः धन्यः भवति यस्य मनसि अहंकारः न भवति यः अनासक्तः भवति अस्मिन् लोके सः अनासक्तः कथ्यते सः शान्त्या जीवनं यापयति इति ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदनां करणं कर्म कर्तेति त्रिविध कर्म संग्रहः अत्र कर्मसंग्रहः अपि त्रिविधं केते ज्ञानं तदनन्तरं ज्ञेयं यत् ज्ञातव्यम् अस्ति यत् अवश्यं ज्ञातव्यं परिज्ञाता यः विजानाति सम्यक् रूपेण ज्ञानं ज्ञानस्य किं ज्ञातव्यं ज्ञानस्य विषयः कः यः ज्ञानं प्राप्नोति त्रिविधा कर्मचोदना तिस्रः एव एताः तिस्र एव कर्मप्रेरणाः भवन्ति ज्ञानं प्रेरणाय भवति ज्ञातव्यं वस्तु अपि ज्ञानं प्रेरणायै भवति ज्ञेयमपि प्रेरणायै भवति परिज्ञाता अपि प्रेरणाय भवति एताः तिस्रः कर्मचोदना कर्मप्रेरणा इति भगवता कथितम् अस्ति करणं कर्म कर्तेति
त्रिविध कर्म संग्रह करणंगपि येन माध्यमेन कार्यं क्रियते। कर्म यत क्रियते कर्ता यह करोति एते कर्म संग्रहे समायान्ति। कर्ता करणं तथा क्रिया त्रिविधं कर्म संग्रह अस्ति। कर्म संग्रहे कर्ता समायाति यतो हि कर्तारं विना कथं कार्यं भवितुं अर्हति। कर्ता प्रथमं समायाति देन तदनन्तरं करणं समायाति येन माध्यमेन कर्म क्रियते यत् साधनभूतं। तदनन्तरं कर्म समायाति यत् क्रियते कर्मसंग्रहे त्रयः समायान्ति करणं कर्म कर्ता। अतः यथार्थरूपेण कथितमस्ति त्रिविधाः कर्मसंग्रहः त्रिविधेषु कर्मसंग्रहेषु कर्ता करणं कर्म एतानि त्रीणि एव समायान्ति। नमो नमः।